Namaste devotees. Today it is the auspicious day of Sri Sita Navami. This day is also called as Sri Sita Jayanti. On this auspicious day, let's listen to a very powerful mantra named Sri Sita Rama Mantra. This mantra is told by Lord Hanuman himself. By listening to this powerful mantra with devotion today for 108 times each in the morning and evening, all financial problems will be solved, negative energies and negative thoughts will be destroyed, difficulties will run away from the life. Blessings of Lord Hanuman and Lord Sita Rama will be obtained along with enormous happiness. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Jai Sita Ram and Jai Hanuman. अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। स्थितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं। स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः। तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः।